श्रीमते रामानुजाय नमः। श्रीवराहस्तुतिः। नमो नमस्ते अखिलकारणाय, नमो नमस्ते अखिलपालकाय, नमो नमस्ते मरणायकाय, नमो नमो दैत्यविमर्दनाय, नमो नमो कारणवामनाय, नारायणायामितविक्रमाय, श्रीसारङ्गचक्रासिगदाधराय नमस्तु तस्मै पुरुषोत्तमाय। नमः पयोराशिनिवासकाय, नमस्तु लक्ष्मीपतये व्ययाय, नमस्तु सूर्योदमितप्रभाय, नमो नमः पुण्यगतगताय, नमो नमर्केन्दुविलोचनाय, नमस्तु ते यज्ञफलप्रदाय, नमस्तु यज्ञाङ्गविराजिताय, नमस्तु ते सज्जनवल्लभाय, नमो नमः कारणकारणाय, नमस्तु शब्दादिविवर्जिताय, नमस्तु ते भीष्टसुखप्रदाय, नमो नमो भक्तमनोरमाय, नमो नमस्ते धृतकारणाय, नमस्तु ते मन्दरधारणाय, नमस्तु ते यज्ञवराहनाम्ने, नमो हिरण्याक्षविदारकाय, नमस्तु ते वामनरूपभाजे, नमस्तु ते क्षेत्रकुलान्तकाय, नमस्तु ते रावणमर्दनाय, नमस्तु ते नन्दसुताग्रजाय, नमस्ते कमलाकान्त, नमस्ते सुखदायिने, श्रीतार्तिनाशिने तुभ्यं भूयो भूयो नमो नमः। श्रीतार्तिनाशिने तुभ्यं भूयो भूयो नमो नमः। श्रीमते रामानुजाय नमः।